श्री गणेशाय नमः। अथ श्री हनुमते स्तोत्रम्। अंजनागर्भसम्भूताम् अग्निमित्रस्य पुत्रकाम् नमामि रामदूतां तां सर्वकार्यार्थसिद्धये। आदित्यसदृशं बालम् अरुणोदयसम्भवम् नमामि रामदूतां तां सर्वकार्यार्थसिद्धये। इंगितज्ञस्य रामस्य दूतकार्यपरायणाम् नमामि रामदूतां तां सर्वकार्यार्थसिद्धये। ईश्वरांश सम्भूताम् ईषणारहितं हरिं नमामि रामदूतां तां सर्वकार्यार्थसिद्धये। उदधिक्रमणं वीरम् उदारचरितं विभुं नमामि रामदूतां तां सर्वकार्यार्थसिद्धये। उरुवेगोत्थिता वृक्षा मुहूर्तां कपिमन्वयुः नमामि रामदूतां तां सर्वकार्यार्थसिद्धये। ऋक्शाखाध्यायिनं शान्तं मृगमाणापदार्चितं नमामि रामदूतां तां सर्वकार्यार्थसिद्धये। ऋकाराद्यक्षरोत्पत्ति ज्ञानपूरितमानसं नमामि रामदूतां तां सर्वकार्यार्थसिद्धये। ऋलृत्यादिवर्णानाम् उच्चारणाविधायकं नमामि रामदूतां तां सर्वकार्यार्थसिद्धये। एधमानशरीरं तां राजमानमुखाकृतिं नमामि रामदूतां तां सर्वकार्यार्थसिद्धये। एक्ष्वाकुकुलवीरस्य रामस्य प्रियपात्रकं नमामि रामदूतां तां सर्वकार्यार्थसिद्धये। औषधाद्रिसमानीता दिव्य औषधिसमन्वितं नमामि रामदूतां तां सर्वकार्यार्थसिद्धये। औत्सुक्यमात्रकालीना शत्रुक्षयकरं विभुं नमामि रामदूतां तां सर्वकार्यार्थसिद्धये। अंजनागर्भसम्भूताम् अग्निमित्रस्य पुत्रकाम् नमामि रामदूतां तां सर्वकार्यार्थसिद्धये। आदित्यसदृशं बालम् अरुणोदयसम्भवम् नमामि रामदूतां तां सर्वकार्यार्थसिद्धये। इंगितज्ञस्य रामस्य दूतकार्यपरायणाम् नमामि रामदूतां तां सर्वकार्यार्थसिद्धये। ईश्वरांश सम्भूताम् ईषणारहितं हरिं नमामि रामदूतां तां सर्वकार्यार्थसिद्धये। उदधिक्रमणं वीरम् उदारचरितं विभुं नमामि रामदूतां तां सर्वकार्यार्थसिद्धये। उरुवेगोत्थिता वृक्षा मुहूर्तां कपिमन्वयुः नमामि रामदूतां तां सर्वकार्यार्थसिद्धये। ऋक्शाखाध्यायिनं शान्तं मृगमाणापदार्चितं नमामि रामदूतां तां सर्वकार्यार्थसिद्धये। ऋकाराद्यक्षरोत्पत्ति ज्ञानपूरितमानसं
नमामि रामदूतं तं सर्वकार्यार्थसिद्धये ह्रील्ध्रीत्यादिवर्णानाम् उच्चारणाविधायकम् नमामि रामदूतं तं सर्वकार्यार्थसिद्धये एधमानशरीरं तं राजमानमुखाकृतिं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये इक्ष्वाकुकुलवीरस्य रामस्य प्रियपात्रकम् नमामि रामदूतं तं सर्वकार्यार्थसिद्धये औषधाद्रिसमानीता दिव्य औषधिसमन्वितं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये औत्सुक्यमात्रकालीन शत्रुक्षयकरं विभुं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये अञ्जनागर्भसम्भूताम् अग्निमित्रस्य पुत्रकां नमामि रामदूतं तं सर्वकार्यार्थसिद्धये आदित्यसदृशं बालम् अरुणोदयसम्भवं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये इंगितज्ञस्य रामस्य दूतकार्यपरायणं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये ईश्वरांशसम्भूतं ईषणारहितं हरिं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये उदधिक्रमणं वीरम् उदारचरितं विभुं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये उरुवेगोत्थिता वृक्षा मुहूर्तां कपिमन्वयुः नमामि रामदूतं तं सर्वकार्यार्थसिद्धये ऋक्शाखाध्यायिनं शान्तं मृगमाणापदार्चितं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये ऋकाराद्यक्षरोत्पत्ति ज्ञानपूरितमानसं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये ह्रील्ध्रीत्यादिवर्णानाम् उच्चारणाविधायकम् नमामि रामदूतं तं सर्वकार्यार्थसिद्धये एधमानशरीरं तं राजमानमुखाकृतिं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये इक्ष्वाकुकुलवीरस्य रामस्य प्रियपात्रकम् नमामि रामदूतं तं सर्वकार्यार्थसिद्धये औषधाद्रिसमानीता दिव्य औषधिसमन्वितं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये औत्सुक्यमात्रकालीन शत्रुक्षयकरं विभुं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये अञ्जनागर्भसम्भूताम् अग्निमित्रस्य पुत्रकां नमामि रामदूतं तं सर्वकार्यार्थसिद्धये आदित्यसदृशं बालम् अरुणोदयसम्भवं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये इंगितज्ञस्य रामस्य दूतकार्यपरायणं नमामि रामदूतं तं
सर्वकार्यार्थसिद्धये ईश्वरांश सम्भूताम् ईषणारहितं हरिं नमामि रामदूतां तां सर्वकार्यार्थसिद्धये उदधिक्रमणं वीरम् उदारचरितं विभुं नमामि रामदूतां तां सर्वकार्यार्थसिद्धये उरुवेगोत्थिता वृक्षा मुहूर्तां कपिमन्वयुः नमामि रामदूतां तां सर्वकार्यार्थसिद्धये ऋक्शाखाध्यायिनं शान्तां मृगमाणापदार्चितं नमामि रामदूतां तां सर्वकार्यार्थसिद्धये ऋकाराद्यक्षरोत्पत्ति ज्ञानपूरितमानसं नमामि रामदूतां तां सर्वकार्यार्थसिद्धये ऋलृत्यादिवर्णानाम् उच्चारणाविधायकं नमामि रामदूतां तां सर्वकार्यार्थसिद्धये एधमानशरीरं तां राजमानमुखाकृतिं नमामि रामदूतां तां सर्वकार्यार्थसिद्धये एक्ष्वाकुकुलवीरस्य रामस्य प्रियपात्रकं नमामि रामदूतां तां सर्वकार्यार्थसिद्धये औषधाद्रिसमानीता दिव्य औषधिसमन्वितं नमामि रामदूतां तां सर्वकार्यार्थसिद्धये औत्सुक्यमात्रकालीना शत्रुक्षयकरं विभुं नमामि रामदूतां तां सर्वकार्यार्थसिद्धये अञ्जनागर्भसम्भूताम् अग्निमित्रस्य पुत्रकां नमामि रामदूतां तां सर्वकार्यार्थसिद्धये आदित्यसदृशं बालम् अरुणोदयसम्भवं नमामि रामदूतां तां सर्वकार्यार्थसिद्धये इङ्गितज्ञस्य रामस्य दूतकार्यपरायणां नमामि रामदूतां तां सर्वकार्यार्थसिद्धये ईश्वरांश सम्भूतां ईषणारहितं हरिं नमामि रामदूतां तां सर्वकार्यार्थसिद्धये उदधिक्रमणं वीरम् उदारचरितं विभुं नमामि रामदूतां तां सर्वकार्यार्थसिद्धये उरुवेगोत्थिता वृक्षा मुहूर्तां कपिमन्वयुः नमामि रामदूतां तां सर्वकार्यार्थसिद्धये ऋक्शाखाध्यायिनं शान्तां मृगमाणापदार्चितं नमामि रामदूतां तां सर्वकार्यार्थसिद्धये ऋकाराद्यक्षरोत्पत्ति ज्ञानपूरितमानसं नमामि रामदूतां तां सर्वकार्यार्थसिद्धये ऋलृत्यादिवर्णानाम् उच्चारणाविधायकं नमामि रामदूतां तां सर्वकार्यार्थसिद्धये एधमानशरीरं तां राजमानमुखाकृतिं नमामि रामदूतां तां सर्वकार्यार्थसिद्धये एक्ष्वाकुकुलवीरस्य रामस्य प्रियपात्रकं नमामि रामदूतां तां सर्वकार्यार्थसिद्धये
औषधाद्रिसमानीता दिव्य औषधि समन्विताम् नमामि रामदूतां तां सर्वकार्यार्थसिद्धये औत्सुक्यमात्रकालीना शत्रुक्षयकरं विभुं नमामि रामदूतां तां सर्वकार्यार्थसिद्धये अञ्जनागर्भसम्भूताम् अग्निमित्रस्य पुत्रकां नमामि रामदूतां तां सर्वकार्यार्थसिद्धये आदित्यसदृशं बालम् अरुणोदयसम्भवं नमामि रामदूतां तां सर्वकार्यार्थसिद्धये इंगितज्ञस्य रामस्य दूतकार्यपरायणाम् नमामि रामदूतां तां सर्वकार्यार्थसिद्धये ईश्वरांश सम्भूताम् ईषणारहितं हरिं नमामि रामदूतां तां सर्वकार्यार्थसिद्धये उदधिक्रमणं वीरम् उदारचरितं विभुं नमामि रामदूतां तां सर्वकार्यार्थसिद्धये उरुवेगोत्थिता वृक्षा मुहूर्तां कपिमन्वयुः नमामि रामदूतां तां सर्वकार्यार्थसिद्धये ऋक्शाखाध्यायिनं शान्तं मृगमाणापदार्चितं नमामि रामदूतां तां सर्वकार्यार्थसिद्धये ऋकाराद्यक्षरोत्पत्ति ज्ञानपूरितमानसं नमामि रामदूतां तां सर्वकार्यार्थसिद्धये ऋलृत्यादिवर्णानाम् उच्चारणाविधायकं नमामि रामदूतां तां सर्वकार्यार्थसिद्धये एधमानशरीरं तां राजमानमुखाकृतिं नमामि रामदूतां तां सर्वकार्यार्थसिद्धये एक्ष्वाकुकुलवीरस्य रामस्य प्रियपात्रकं नमामि रामदूतां तां सर्वकार्यार्थसिद्धये औषधाद्रिसमानीता दिव्य औषधि समन्वितं नमामि रामदूतां तां सर्वकार्यार्थसिद्धये औत्सुक्यमात्रकालीना शत्रुक्षयकरं विभुं नमामि रामदूतां तां सर्वकार्यार्थसिद्धये अञ्जनागर्भसम्भूताम् अग्निमित्रस्य पुत्रकां नमामि रामदूतां तां सर्वकार्यार्थसिद्धये आदित्यसदृशं बालम् अरुणोदयसम्भवं नमामि रामदूतां तां सर्वकार्यार्थसिद्धये इंगितज्ञस्य रामस्य दूतकार्यपरायणां नमामि रामदूतां तां सर्वकार्यार्थसिद्धये ईश्वरांश सम्भूताम् ईषणारहितं हरिं नमामि रामदूतां तां सर्वकार्यार्थसिद्धये उदधिक्रमणं वीरम् उदारचरितं विभुं नमामि रामदूतां तां सर्वकार्यार्थसिद्धये उरुवेगोत्थिता वृक्षा मुहूर्तां कपिमन्वयुः नमामि रामदूतां तां सर्वकार्यार्थसिद्धये ऋक्शाखाध्यायिनं शान्तं
मृगमाणापदार्चितं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये ऋकाराद्यक्षरोत्पत्ति ज्ञानपूरितमानसं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये ऋलृत्यादिवर्णानाम् उच्चारणाविधायकं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये एधमानशरीरं तं राजमानमुखाकृतिं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये इक्ष्वाकुकुलवीरस्य रामस्य प्रियपात्रकं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये औषधाद्रिसमानीता दिव्य औषधिसमन्वितं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये औत्सुक्यमात्रकालीना शत्रुक्षयकरं विभुं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये अञ्जनागर्भसम्भूताम् अग्निमित्रस्य पुत्रकां नमामि रामदूतं तं सर्वकार्यार्थसिद्धये आदित्यसदृशं बालम् अरुणोदयसम्भवं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये इङ्गितज्ञस्य रामस्य दूतकार्यपरायणं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये ईश्वरांशसम्भूतं ईषणारहितं हरिं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये उदधिक्रमणं वीरम् उदारचरितं विभुं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये उरुवेगोत्थिता वृक्षा मुहूर्तं कपिमन्वयुः नमामि रामदूतं तं सर्वकार्यार्थसिद्धये ऋक्शाखाध्यायिनं शान्तं मृगमाणापदार्चितं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये ऋकाराद्यक्षरोत्पत्ति ज्ञानपूरितमानसं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये ऋलृत्यादिवर्णानाम् उच्चारणाविधायकं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये एधमानशरीरं तं राजमानमुखाकृतिं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये इक्ष्वाकुकुलवीरस्य रामस्य प्रियपात्रकं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये औषधाद्रिसमानीता दिव्य औषधिसमन्वितं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये औत्सुक्यमात्रकालीना शत्रुक्षयकरं विभुं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये अञ्जनागर्भसम्भूताम् अग्निमित्रस्य पुत्रकां नमामि रामदूतं तं सर्वकार्यार्थसिद्धये आदित्यसदृशं बालम् अरुणोदयसम्भवं
नमामि रामदूतां तां सर्वकार्यार्थसिद्धये इंगितज्ञस्य रामस्य दूतकार्यपरायणां नमामि रामदूतां तां सर्वकार्यार्थसिद्धये ईश्वरांश सम्भूतां ईषणारहितां हरिं नमामि रामदूतां तां सर्वकार्यार्थसिद्धये उदधिक्रमणं वीरम् उदारचरितं विभुं नमामि रामदूतां तां सर्वकार्यार्थसिद्धये उरुवेगोत्थिता वृक्षा मुहूर्तां कपिमन्वयुः नमामि रामदूतां तां सर्वकार्यार्थसिद्धये ऋक्शाखाध्यायिनं शान्तां मृगमाणापदार्चितं नमामि रामदूतां तां सर्वकार्यार्थसिद्धये ऋकाराद्यक्षरोत्पत्ति ज्ञानपूरितमानसं नमामि रामदूतां तां सर्वकार्यार्थसिद्धये ऋलृत्यादिवर्णानाम् उच्चारणाविधायकं नमामि रामदूतां तां सर्वकार्यार्थसिद्धये एधमानशरीरं तां राजमानमुखाकृतिं नमामि रामदूतां तां सर्वकार्यार्थसिद्धये एक्ष्वाकुकुलवीरस्य रामस्य प्रियपात्रकं नमामि रामदूतां तां सर्वकार्यार्थसिद्धये औषधाद्रिसमानीता दिव्य औषधिसमन्वितं नमामि रामदूतां तां सर्वकार्यार्थसिद्धये औत्सुक्यमात्रकालीना शत्रुक्षयकरं विभुं नमामि रामदूतां तां सर्वकार्यार्थसिद्धये अञ्जनागर्भसम्भूतां अग्निमित्रस्य पुत्रकां नमामि रामदूतां तां सर्वकार्यार्थसिद्धये आदित्यसदृशं बालम् अरुणोदयसम्भवं नमामि रामदूतां तां सर्वकार्यार्थसिद्धये इंगितज्ञस्य रामस्य दूतकार्यपरायणां नमामि रामदूतां तां सर्वकार्यार्थसिद्धये ईश्वरांश सम्भूतां ईषणारहितं हरिं नमामि रामदूतां तां सर्वकार्यार्थसिद्धये उदधिक्रमणं वीरम् उदारचरितं विभुं नमामि रामदूतां तां सर्वकार्यार्थसिद्धये उरुवेगोत्थिता वृक्षा मुहूर्तां कपिमन्वयुः नमामि रामदूतां तां सर्वकार्यार्थसिद्धये ऋक्शाखाध्यायिनं शान्तां मृगमाणापदार्चितं नमामि रामदूतां तां सर्वकार्यार्थसिद्धये ऋकाराद्यक्षरोत्पत्ति ज्ञानपूरितमानसं नमामि रामदूतां तां सर्वकार्यार्थसिद्धये ऋलृत्यादिवर्णानाम् उच्चारणाविधायकं नमामि रामदूतां तां सर्वकार्यार्थसिद्धये एधमानशरीरं तां राजमानमुखाकृतिं नमामि रामदूतां तां
सर्वकार्यार्थसिद्धये इक्ष्वाकुकुलवीरस्य रामस्य प्रियपात्रकं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये औषधाद्रिसमानीता दिव्य औषधिसमन्वितं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये औत्सुक्यमात्रकालीन शत्रुक्षयकरं विभुं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये अञ्जनागर्भसम्भूताम् अग्निमित्रस्य पुत्रकां नमामि रामदूतं तं सर्वकार्यार्थसिद्धये आदित्यसदृशं बालम् अरुणोदयसम्भवं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये इंगितज्ञस्य रामस्य दूतकार्यपरायणं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये ईश्वरांशसम्भूतं ईशणारहितं हरिं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये उदधिक्रमणं वीरम् उदारचरितं विभुं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये उरुवेगोत्थिता वृक्षा मुहूर्तां कपिमन्वयुः नमामि रामदूतं तं सर्वकार्यार्थसिद्धये ऋक्शाखाध्यायिनं शान्तं मृगमाणापदार्चितं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये ऋकाराद्यक्षरोत्पत्ति ज्ञानपूरितमानसं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये ऋलृत्यादिवर्णानाम् उच्चारणाविधायकं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये एधमानशरीरं तं राजमानमुखाकृतिं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये इक्ष्वाकुकुलवीरस्य रामस्य प्रियपात्रकं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये औषधाद्रिसमानीता दिव्य औषधिसमन्वितं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये औत्सुक्यमात्रकालीन शत्रुक्षयकरं विभुं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये अञ्जनागर्भसम्भूताम् अग्निमित्रस्य पुत्रकां नमामि रामदूतं तं सर्वकार्यार्थसिद्धये आदित्यसदृशं बालम् अरुणोदयसम्भवं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये इंगितज्ञस्य रामस्य दूतकार्यपरायणं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये ईश्वरांशसम्भूतं ईशणारहितं हरिं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये उदधिक्रमणं वीरम् उदारचरितं विभुं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये
उरुवेगोत्थिता वृक्षा मुहूर्तां कपिमन्वयुः नमामि रामदूतां तां सर्वकार्यार्थसिद्धये ऋक्शाखाध्यायिनं शान्तां मृगमाणापदार्चितां नमामि रामदूतां तां सर्वकार्यार्थसिद्धये ऋकाराद्यक्षरोत्पत्ति ज्ञानपूरितमानसां नमामि रामदूतां तां सर्वकार्यार्थसिद्धये ऋलृत्यादिवर्णानाम् उच्चारणाविधायकां नमामि रामदूतां तां सर्वकार्यार्थसिद्धये एधमानशरीरं तां राजमानमुखाकृतिं नमामि रामदूतां तां सर्वकार्यार्थसिद्धये एक्ष्वाकुकुलवीरस्य रामस्य प्रियपात्रकां नमामि रामदूतां तां सर्वकार्यार्थसिद्धये औषधाद्रिसमानीता दिव्य औषधिसमन्वितां नमामि रामदूतां तां सर्वकार्यार्थसिद्धये औत्सुक्यमात्रकालीना शत्रुक्षयकरं विभुं नमामि रामदूतां तां सर्वकार्यार्थसिद्धये अञ्जनागर्भसम्भूतां अग्निमित्रस्य पुत्रकां नमामि रामदूतां तां सर्वकार्यार्थसिद्धये आदित्यसदृशं बालम् अरुणोदयसम्भवं नमामि रामदूतां तां सर्वकार्यार्थसिद्धये इङ्गितज्ञस्य रामस्य दूतकार्यपरायणां नमामि रामदूतां तां सर्वकार्यार्थसिद्धये ईश्वरांशसम्भूतां ईषणारहितं हरिं नमामि रामदूतां तां सर्वकार्यार्थसिद्धये उदधिक्रमणं वीरम् उदारचरितं विभुं नमामि रामदूतां तां सर्वकार्यार्थसिद्धये उरुवेगोत्थिता वृक्षा मुहूर्तां कपिमन्वयुः नमामि रामदूतां तां सर्वकार्यार्थसिद्धये ऋक्शाखाध्यायिनं शान्तां मृगमाणापदार्चितां नमामि रामदूतां तां सर्वकार्यार्थसिद्धये ऋकाराद्यक्षरोत्पत्ति ज्ञानपूरितमानसां नमामि रामदूतां तां सर्वकार्यार्थसिद्धये ऋलृत्यादिवर्णानाम् उच्चारणाविधायकां नमामि रामदूतां तां सर्वकार्यार्थसिद्धये एधमानशरीरं तां राजमानमुखाकृतिं नमामि रामदूतां तां सर्वकार्यार्थसिद्धये एक्ष्वाकुकुलवीरस्य रामस्य प्रियपात्रकां नमामि रामदूतां तां सर्वकार्यार्थसिद्धये औषधाद्रिसमानीता दिव्य औषधिसमन्वितां नमामि रामदूतां तां सर्वकार्यार्थसिद्धये औत्सुक्यमात्रकालीना शत्रुक्षयकरं विभुं नमामि रामदूतां तां सर्वकार्यार्थसिद्धये